ॐ श्री बालसायिरां दशकं मुप्पति ओन् बलिदर्प उच्छेतः बलियन् चेरुकै अळितल् प्रीत्या धैत्यः तव तनुमः प्रेक्षणात् सर्वथापि त्वामाराध्यन् अजितरचयन् अञ्जलिं सञ्जात् मत्तः किं ते समभिलषितं विप्रसूनो वधत्वं व्यक्तं भक्तं भवनमवनीं वा अपि सर्वं प्रदास्ये कामक्षीणा भलिखिरमुपाकर्ण्य कारुण्यपूर्णोऽपि अस्योत्सेखं शमयितुमनाः दैत्यवंशं प्रशंसन् भूमिं पादत्रयपरिमितां प्रार्थयामासिथत्वं सर्वं देहीति तु निगदिते कस्य हास्यन्न वा स्यात् विश्वेशं मां त्रिपथमिह किं याचसे बालिशस्त्वं सर्वां भूमिं वृणु किममुनेति आलभ त्वां सदृप्यन् त्रिपदपरिपूत्यक्षमः क्षेपवाधान् बन्धं अत तर्होऽपि घाटोपशान्त्यै पादत्रय्यायधिनमुदितः विष्टपैर्नापि दुष्येत् इत्युक्तेऽस्मिन् वरथ भवते धातुकामेथतोऽयं दैत्याचार्यः तव खलु परीक्षार्तिनः प्रेरणार्थं मामाधेयं हरिरयमिति व्यक्तमेवाबभाषे याचत्येवं यदि या स भगवान् पूर्णकामोऽस्मि सोऽहं दास्यामेव स्थिरमिति वदन् काव्यशब्दोऽपि दैत्यहा विन्ध्यावल्यानिजतयितया दत्तपाध्यायतुभ्यम् चित्रं चित्रं सकलमपि सः पूर्वं निःसन्देहम् तिकुलपतौ त्वय्य शेषार्पणं तत् व्यातन्वाने मुमुचुः ऋषयः सामराः पुष्पवर्षम् दिव्यं रूपन् तव च धितं पश्यतां विश्वभाजाम् उच्चैरुच्चैरवृधत् अवधीकृत्य विश्वाण्डभाण्डं त्वत्पादाग्रं निजपथगतं पुण्ठरीकोद्भवोऽसौ कमण्ठलुतो यैः असि चतपुनात् यज्झलं विश्वलोकान् हर्षोत्कर्षात् सुपहुननृते खेचरैरुत्सवेस्मिन् भेरिं निघ्नन्भुवनमचरत् जाम्बवान् भक्तिशाली तावद्धैत्यास्त्वनुमधिमृते भर्धुरा रक्तयुद्धाः देवो फेधैर्भवतनुचरैः सङ्गता भङ्गमापन् कालात्मा यं वसति पुरतः यत्त्वशात् प्राक्चिदा स्मः किं वो युद्धैरिति बलिकिरा ेथ पातालमापुः पाशैर्बद्धं पथगपतिना दैत्यमुच्चैरवादीः तार्तीयीकं दिश मम पदं किन्न विश्वेश्वरोऽसि पादं मूर्ध्नि प्रणय भगवन्नित्यकम्बं वदन्तम् प्रह्लादस्तं स्वयमुपगतः मानयन् अस्थवित्वां दर्भोच्छिद्यैविहितमखिलं दैत्यसिद्धोऽसि पुण्यैः लोकस्ते स्तुत्रिदिवविजये वासवध्वं च पश्चात् मत्सायुज्यं भज च पुनरिति अन्वघृण्णाभलिन्तं विप्रैसन्दानितमखवरहा पाहि वातालयेश